व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि अन्तादिवच् इति सूत्रस्य व्याख्यानं चलति। अद्य पूर्वदिने यावन्तो अंशः व्याख्यातः तदनन्तरम् अत्र अग्रे विचार्यते। पूर्वदिने विचारः आसीत् यत् अत्र अन्तवद्भावस्य अत्र आद्यन्तवद्भावे प्रयोजनं किं वर्तते तस्मिन् विषये अत्र अन्तवत् प्रयोजन विचार विषये स्वरितत्व विषये प्रयोजनं कथितं। यत् स्वरितत्वे प्रयोजनं कार्याहार्य अत्र क्री धातोः हण्यत् प्रत्यये कार्यहारि इति शब्दो निष्पद्यते। स्त्रीत्ववीक्षां टापि सति कार्याहार्य इति भवति। अत्र अन्तवद्भावेन तित् प्रत्ययान्तत्वमादाय तित् स्वरितम् इति सूत्रेण अन्तोदात्तता भवति इति एतस्य प्रयोजनमत्र जायते। तेन यत्र एकादेशः न भवति तत्र तु स्वयमेव कार्यहार्यः इत्यादौ तिस्वरितमिति सूत्रं सिद्ध्यति, किन्तु यत्र टापि कार्यं वर्तते तत्र दोषः। एतद्विषये भाष्यकारः किमपि अन्यत् समाधानं प्रस्तौति। सः कथयति स्वरितत्वं प्रतिषेधात् इति वार्तिकं वर्तते। यस्य व्याख्यानं विदधाति तत्र भाष्यकारः स्वरितत्वं क्रियताम् एकादेश इति किमत्र करितव्यम्। अर्थात् अत्र कार्य इत्यवस्थायां टापि सति कार्य अ इत्यत्र एकादेश अर्थात् अत्र अकाशवर्णे दीर्घ इति दीर्घरूपः एकादेशः प्राप्यते। अथ च तित् स्वरितम् इति सूत्रेण अन्तोदात्तता प्राप्यते। किमत्र करणीयम्? यतो उभयोः प्राप्तिर्भवति एक कालावच्छेदेनैव। तदा उच्यते परत्वात् स्वरितत्वं भविष्यति विप्रतिषेधे। अर्थात अत्र परत्वात् तित् स्वरितम् इति सूत्रेण अन्तोदात्तता भवति इति समाहितम्। तदा उच्यते नैषयुक्तो विप्रतिषेधः। अत्र विप्रतिषेधः उचितः नास्ति। कथमिति? अत्र एकादेशः नित्यः। कृतेपि स्वरितत्वे प्राप्नोति अकृतेपि। कृताकृत प्रसंगी विधिर्नित्यः इति नियमः वर्तते। एकादेशः तत्र नित्यः भवति, अतः अत्र नित्यत्वात् अत्र एकादेशः पूर्वं भविष्यति, अनन्तरं स्वरितत्वं भविष्यति इति कश्चन समाहितवान्। तदा अपरः कथयति एवं न, अनित्यः एकादेशः। एकादेशः अनित्यः भवति। कथमनित्यः? यतो यदा स्वरितत्वं न भवति तदा कार्य अ इत्यत्र
स्वरितत्व प्रतिज्ञानात् पूर्वम् अत्र एकादेशः भवति। अत्र कार्य इत्यत्र यः घटकः अकारः प्रत्यय स्वरेण उदात्तः वर्तते, स्वयमेव आप इति यः वर्तते स अनुदात्तः वर्तते। अतः पूर्वम् एकादेशः भवति, अनन्तरं स्वरविज्ञानं क्रियते इति मतं वर्तते। किन्तु अत्र एकादेशः यदा उदात्त अनुदात्तयोः स्थाने भवति, यदा अत्र किं क्रियते, पूर्वम् एकादेशः क्रियते। यदा स्वरविधानं क्रियते तदा स्वरानुदात्तयोः स्थाने भवति। नियमः वर्तते स्वरभिन्नस्य प्राप्नुवन् विधिरनित्यः भवति। अतः स्वरभिन्नस्य प्राप्तिर्भवति कृते अकृति इति अन्यः नियमः। तदा उच्यते एवं नास्ति। एकादेशः अन्तरङ्गः वर्तते, स्वरितत्वं बहिरङ्गं वर्तते। अतः असिद्धं बहिरङ्गम् अन्तरङ्गे इति नियमस्य सत्त्वात् उभयोः एकादेशस्वरितयोः प्राप्तयोः अन्तरङ्गत्वात् अत्र एकादेशः पूर्वं भविष्यति, अनन्तरं स्वरः भविष्यति। प्रश्नः भवति का अन्तरङ्गता? उच्यते अत्र वर्णौ आश्रित्य एकादेशः। अत्र पूर्वपरयोः वर्णयोः स्थाने एकादेशः भवति। स्वरितत्वं पदस्य भवति, अतः अन्तर्भूतनिमित्तकत्वम् अन्तरङ्गत्वं, बहिर्भूतनिमित्तकत्वं बहिरङ्गत्वं। पदस्य बहिर्भूतत्वात् वर्णस्य अन्तर्भूतत्वात् अत्र अन्तरङ्गत्वम् एकादेशस्य स्वरितस्य बहिरङ्गत्वं सिद्ध्यति। उच्यते स्वरितत्वमपि अन्तरङ्गम्। स्वरितत्वमपि अन्तरङ्गं भवति। कथम् अन्तरङ्गं भवति? पदग्रहणं परिमाणार्थं वर्तते, न तु मुख्यतया तत् उद्देश्यं वर्तते। फलतः उभयोः अन्तरङ्गयोः परत्वात् तत्स्वरितत्वं भविष्यति। स्वरितत्वे कृते अत्र किं भवति? अत्र तत्र स्वरितानुदात्तः एकादेशः स्वरिते वानुदात्ते पदादो इति सूत्रेण अत्र स्वरितः भविष्यति। एवं रूपेण अत्र स्वरितत्वस्य सत्त्वात् न कश्चन दोषः, अर्थात् अत्र दोषः न भवितुमर्हति। एकं समाधानम्। अपरं समाधानं वर्तते लिङ्गविशिष्टग्रहणाद्वा प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति कश्चन नियमः वर्तते, परिभाषा वर्तते। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति। अनया परिभाषया अत्र स्वरितत्वं भविष्यति। एतस्य व्याख्यानं भाष्यग्रन्थस्य कैयटः कथयति। तित्स्वरितम् इति तिदिति प्रत्ययग्रहणम् इति वचनात् प्रत्ययग्रहणे यस्मात् सविहितस्तदादेः तदन्तस्य ग्रहणम् इत्यस्य नियमस्य सत्त्वात् तदन्तस्य इति ग्रहणात् अत्र तस्य च इति प्रातिपदिकत्वात्, तदन्तस्य अर्थात् तदन्तस्य प्रातिपदिकत्वात् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य ग्रहणम् इति परिभाषायाः उपस्थानं भवति। फलतः अनया परिभाषया अत्र लिङ्गविशिष्ट अर्थात् स्त्रीलिङ्गप्रत्ययविशिष्टः यः कार्याशब्दः हार्याशब्दः एतस्यापि तित् प्रत्ययान्तत्वेन ग्रहणं स्यात् और तित् स्वरिते वितरणे स्वरितत्वं भवितुमर्हति, न कश्चन दोषः। अग्रे तावत् उच्यते अस्तु तर्हि पूर्वपदान्तो दात्तत्वं च प्रयोजनम्। पूर्वपदान्तो दात्तत्वम् अत्र भवति। गुडोदकम्। अत्र एकं सूत्रं वर्तते उदके केवले। उदके केवले इत्यत्र अनेन सूत्रेण गुडोदकम् इत्यत्र मथितोदकम् इत्यत्र उदके शब्दे परे
अत्र गुडशब्दस्य मथितशब्दस्य च अत्र अन्तोदात्तता भवति। पूर्वपदोत्तरपदयोः एकादेशः पूर्वपदस्य अन्तवद्धा भवति। अत्र यदा गुडोदकं मथितोदकम् इत्यत्र पूर्वपदत्वम् उत्तरपदत्वम् आनेय तत्र एकादेशे कृते गुडो इत्यत्र पूर्वान्तवद्भावेन अत्र पूर्वपदत्वं दकम् इत्यत्र उत्तरपदत्वं तथैव मथितोदकम् इत्यत्रापि तेन दकम् इत्यंशस्य उत्तरपदस्य सत्वात् गुडो इत्यत्र मथितो इत्यत्र ओकारस्य उदात्तत्वं भवति उदके केवले इति सूत्रेण। तेन अत्रुक्तं मथितोदकं पूर्वपदोत्तरपदयोः एकादेशः पूर्वपदस्य अन्तवद् भवति यथा शक्येत कर्तुम्। उदके केवले पूर्वपदस्य अन्तः उदात्तः भवति इत्यत्र समाहितं भगवता भाष्यकारेण। तर्हि क्व स्यात्, क्व तत्र उदके केवले पूर्वपदस्य अन्तः उदात्तः भवति, क्व तर्हि स्यात् यत्र एकादेशः नास्ति तथा स्थले तथा भवितुमर्हति। यदा उदश्यित उदकं वयाश्रितत्वात् अत्र निषेधः न भवति। एकदेश विकृतस्य अनन्यत्वात् अत्र दक् शब्दस्यापि उदक शब्द ग्रहणेन ग्रहणात् पूर्वपदं प्रति अन्तवत्वं युज्यते, अतः अत्र कश्चन दोषः न भवति। तथापि अत्र अनया रीत्या एतस्य समाधानम् अत्र प्रस्तुतं भगवता भाष्यकारेण। यद् पूर्वपदे पूर्वोत्तरपदे एकादेशः पूर्वपदस्य अन्तवद् भवति यथा शक्ये तथा कर्तुम्, अर्थात् उदके केवले पूर्वपदस्य अन्तः उदात्तः भवति। अकेवले उदके अत्र उदके केवले इति सूत्रविषये तथैव चिन्तितमस्ति। यतोहि अत्र अत्र किमस्ति, उदके केवले इति यत् सूत्रमस्ति तत् अत्र अत्र एतत् सूत्रं कथयति यत् अकेवलं मिश्रं तद्वाचिनि समासे उदके परे पूर्वपदम् अन्तोदात्तं भवति। अकेवलं मिश्रं, अकेवलं नाम मिश्रं तद्वाचिनि समासे उदके परे, उदके शब्दे परे पूर्वपदम् अन्तोदात्तं भवति। अत्र गुडोदकम् इत्येव वर्तते। स्वरे कृते अत्र एकादेशः, स्वरिते वानुदात्ते पदात् पक्षे स्वरितः। अकेवले किं शीतोदकम्। अच्छा, शीतोदकम् इत्यत्र शीतम् उदकस्यैव गुणं भवति। शीतोदकम् इत्येव अत्र न, गुडोदकम् अत्र अकेवले, तत्र अकेवले वर्तते। तो शीतोदकम् अत्र केवले वर्तते, अतः अत्र न भवति इत्यर्थः। इति व्याख्यातम् एतत् सूत्रम् अन्येषु ग्रन्थेषु। तत्र गुड इति किमस्ति, उदकात् भिन्नं वर्तते। शीतोदकम् इत्यत्र शीतमपि उदकस्यैव वर्तते गुणः, अतः अत्र तत्र दोषः वर्तते, किन्तु अत्र तु स्यात्। अतएव अत्र उच्यते यत् कैयटः कथयति उभयाश्रयत्वात् तत्र निषेधः न भवति। उभयाश्रयत्वम् अत्र वर्तते गुडोदकयोः। एकादेश विकृतस्य अन्यत्वात् दक् शब्दस्यापि उदक शब्द ग्रहणेन ग्रहणात् पूर्वपदं प्रति अन्तोदात्तत्वम् अत्र भवति। अग्रे तावत् वार्तिकं वर्तते पूर्वपदान्तत्वोदात्तत्वं च।
पूर्व पदांतो दातृत्वं च विप्रतिषेधात् पूर्व पदांतो दातृत्वं क्रियताम एकादेशः किमत्र कर्तव्यम् पूर्व पदांतो दातृत्वात् पूर्व पदस्यांतो दातृत्वं क्रियताम अथवा स्वरितत्वं वा क्रियताम किं करणीयम् अत्र उच्यते परत्वात् पूर्व पदांतो दातृत्वं पूर्व पदांतो दातृत्वस्य अवकाशः वर्तते उदाश्रित उदकम् इति तस्य अवकाशः एकादेशस्य अवकाशः भवति तत्र दण्डाग्रं शोपाग्रम् इति अत्र मथितोदकं गूढोदकम् अत्र उभयोः प्राप्तिर्भवति एककालावच्छेदेनैव एकादेशस्य प्राप्तिर्भवति पूर्वपदस्यन्तो दातृत्वस्य प्राप्तिः भवति अत्र किं भवेत् उच्यते पूर्वपदान्तो दातृत्वं भवति विप्रतिषेधेन स च अवश्यं विप्रतिषेधः आश्रयणीयः इति अत्र कथयति अत्र स्वरः बहिरङ्गः इति पूर्वम् उक्तमेव अतः अत्र अपूर्वं नैव एतत् कथनं वर्तते एकादेश प्रसंगः अन्तरङ्गबलीयस्त्वात् इति वक्ष्यमाणत्वात् नेन्द्रस्य परस्य इति ज्ञापकाश्रयणेन च अत्र तस्य परिहारः भवति एवं रूपेण अत्र परत्वात् तत्र एकादेशः भविष्यति एकादेशस्य अनन्तरम् अत्र उभयाश्रितत्वात् अत्र उदात्तत्वं स्यात् एकादेश उदात्तः अत्र न कश्चन दोषः भवति अग्रे तावत् विचार्यते एकादेशैः स्वरिता प्रसिद्धिः एकादेशे च हि स्वरितस्य अप्रसिद्धिः स्यात् यो हि मन्यते अस्तु अत्र एकादेशः एकादेशे कृते पूर्वपदस्य अन्तोदात्तत्वं भविष्यति इति स्वरितत्वं तस्य सिद्ध्यति तदा उच्यते स्वरिते वानुदात्ते पदादो इति सूत्रेण वैकल्पिकः स्वरितः अत्र भवति गुडोदकं मथितोदकम् इत्यत्र अर्थात एकादेशस्य उदात्तत्वमेव पूर्वपदस्य अन्तोदात्तत्वेन स्यात् पूर्वं तु पूर्वपदान्तो दात्तत्वे सति अनुदात्तं पदमेकवचनम् इति उदक शब्दः अनुदात्तः इति एकादेशः पक्षे स्वरितः भवति इति एवं रूपेण स्वरितत्वम् अपि प्रतिपादितवान् अत्र कैयटः भाष्यव्याख्यात्रा कैयटेन अत्र तथा विहितम् अग्रे तावत् भाष्यकारः एतद्विषये विचारयति कृदन्त प्रकृतिस्वरत्वं च प्रयोजनम् कृदन्त प्रकृतिस्वरत्वम् अपि एतस्य प्रयोजनं वर्तते कथं प्राटिता प्राशिता इत्यत्र अत्र कृद्गत्योरेकादेशः अत्र प्रपूर्वक अट धातुः प्रपूर्वक अश धातुः अत्र त्रिच प्रत्ययः तेन इडागमे सति प्राटिता प्राशिता सवर्ण दीर्घे सति प्राटिता प्राशिता इति भवति अत्र कृतगत्योः एकादेशः अर्थात अत्र कृत प्रत्ययान्तस्य अटिता इत्यस्य अशिता इत्यस्य गतिसंज्ञकेन प्र इत्यनेन अत्र एकादेशः सवर्ण दीर्घरूपः एकादेशः भवति अनन्तरम् अन्तवद्भावात् गतित्वम् अत्र प्र इत्यत्र आयाति यथा शक्यते कर्तुं गतिकारको पदात् कृदन्तम् उत्तरपदं प्रकृतिस्वरम् अत्र भवति गतिकारको पदात् कृत इति सूत्रेण अत्र किं करणीयं क्व तर्हि स्यात् अतएव प्रश्नः उच्यते यत्र न एकादेशः प्रकारकः प्रकरणं तो अत्र तो तस्य चरितार्थः भवति कृदन्त प्रकृतिस्वरत्वं च कृदन्त प्रकृतिस्वरत्वं च प्रकृदन्त प्रकृतिस्वरत्वं विप्रतिषेधात् अतः अत्र किं भवति कृदन्त प्रकृतिस्वरत्वं भवति विप्रतिषेधात् गतिकारकोपदात् कृत इति सूत्रेण तो कृदन्त प्रकृतिस्वरत्वं क्रियताम् एकादेशः वा क्रियताम् किमत्र करणीयम् तदा उच्यते कृदन्त प्रकृतिस्वरत्वं भवति विप्रतिषेधेन अर्थात विपूर्व प्रतिषेधेन एतस्य स्थितिः जायते तो कृदन्त प्रकृतिस्वरस्य कथम् अत्र विप्रतिषेधः प्रश्नः भवति तदा उच्यते कृदन्त प्रकृतिस्वरत्वं स्वरस्य अवकाशः प्रकारकः
प्रकरणमित्यत्र वर्तते। एकादेशस्य अवकाशः दण्डाग्रं क्षुपाग्रम् इत्यत्र वर्तते। अत्र प्राटिता प्राशिता अत्र उभयोः प्राप्तिर्वर्तते। तत्र कृदन्त प्रकृतिसरत्वम् अत्र विप्रतिषेधेन भवति इत्येव रूपेण समाहितं कैयटेन तत्र भाष्यकारेण। अग्रे तावत् भाष्यकारः पुनः कथयति कृदन्त प्रकृतिसरत्वं भवति विप्रतिषेधेन। कृदन्त प्रकृतिसरत्वम् अत्र पूर्वं जायते। अथ च एतस्मिन् विषये इत्थमपि प्रतिपादयति यत् अयं विप्रतिषेधः अवश्यमेव आश्रयितव्यः, अर्थात एतस्य स्वीकारः आवश्यकः एव वर्तते। अग्रे तावत् पृथक् वार्तिकं वर्तते। एकादेशे हि अप्रसिद्धि उत्तरपदस्य अपरत्वात्। यदा एकादेशः भवति तदा उत्तरपदस्य अपरत्वात् अप्रसिद्धिः स्यात्। अर्थात यो हि मन्यते अस्तु अत्र एकादेशः, पूर्वम् एकादेशः भवति अनन्तरम् उत्तरपदस्य स्थितिः भवत्येव, तदा उच्यते एकादेशः भवतु न, किन्तु एकादेशे कृते कृदन्त प्रकृतिसरत्वं भविष्यति। गतिकारको पदात् कृत् इत्यनेन कृदन्त प्रकृतिसरत्वं भविष्यति। कृदन्त प्रकृतिसरत्वं तस्य न सिद्ध्यति। कृदन्त प्रकृतिसरत्वं भविष्यति, कृदन्त प्रकृतिसरत्वं न सिद्ध्यति। कथं किं कारणम्? उत्तरपदस्य अपरत्वात्। उत्तरपदत्वं नास्त्येव, यतो एकादेशः कृतः। तदा उच्यते न हि इदानीम् एकादेशे कृते उत्तरपदं परं भवति। अर्थात एकादेशे कृते उत्तरपदस्य परता न भवितुमर्हेत्। तदा उच्यते कथं न भवितुमर्हेत्? अन्तादिवद् भावेन तत्र भवितुं शक्नोति। ननु च अन्तादिवद् भावेन परं स्यात्। तदा उच्यते यदा अन्तादिवद् भावेन पूर्वपदत्वमपि अङ्गीक्रियते उत्तरपदत्वमपि अङ्गीक्रियते तदा उभतः आश्रयणं स्यात्। उभतः आश्रयणे अन्तादिवद् भावः न भवति इत्यत्र समाहितवान् भाष्यकारः। एतस्य विषये कैयटः लिखति यत् एकादेशेन व्यवधानात्, एकादेशेन अत्र व्यवधानं भवति, न च एकदेश विकृतस्य अनन्यतात् उत्तत्पदं परं भविष्यति इति कश्चन उक्तवान्। तदा उच्यते एकादेशस्य तु पूर्वं प्रति अन्तवद्भावेन स्वरः सेत्स्यति। अर्थात एकादेशस्य तु पूर्वं प्रति अन्तवद्भावेन अत्र स्वरः सेत्स्यति। तदा इत्थं कल्पयितुं युक्तं प्राशनम् इत्यादो दोषप्रसङ्गात्। तथा ही अशन शब्दः लित्स्वरेण आद्युदात्तः। तत्र एकादेशस्य पूर्वं प्रति अन्तवत्वे प्रत्ययात् पूर्वम् उदात्तभावः नास्ति इति कथम् उत्तरपदस्य स्वरः स्यात्? तस्मात् पूर्वं स्वरः कर्तव्यः, पश्चात् एकादेशः। एवं रूपेण समाहितवान्। अग्रे तावत् तत्रैव अपरमपि वार्तिकं वर्तते। तद्वार्तिकं कथयति यत् उत्तरपदवृद्धिश्चैकादेशात् भवति विप्रतिषेधेन। उत्तरपदवृद्धिश्च एकादेशात् भवति विप्रतिषेधेन। विप्रतिषेधात् पूर्व विप्रतिषेधेन परत्वात् भवति इत्यर्थः। उत्तरपदवृद्धेः अवकाशः पूर्वत्रैगर्तकः इति वर्तते, अपरत्रैगर्तकः इति वर्तते। एकादेशस्य अवकाशः दण्डाग्रं क्षुपाग्रम् इति वर्तते। एकत्र उभयोः प्रसङ्गः। कथं भूतः स प्रसङ्गः? तदा उच्यते इह उभयं प्राप्नोति। पूर्वैषु कामशमः अथवा अपरैषु कामशमः अत्र इषु कामशम इति शब्दः वर्तते। अत्र उत्तरपदस्य वृद्धिर्भवति, तेन ऐषु कामशमः इति भवति। पूर्व इति शब्देन अत्र कार्यसते पूर्वैषु कामशपः अपरैषु कामशमः इति भवति। पूर्वेषु त्रिगर्तेषु भवः इति विग्रहे अत्र तथार्थोत्तरपदसमाहारे च इत्यनेन समासः भवति। सुसर्वार्धाद्दिक्शब्देभ्यो जनपदस्य इत्यदन्तविधिना अवृद्धादपि अत्र गुञ् प्रत्ययः भवति।
दिशो मद्राणाम् इति उत्तरपदवृद्धिर्भवति तदा उच्यते ननु च प्राचां ग्रामनगराणाम् इत्यस्याः वृद्धे अवकाशः दर्शनीयः। एवं तर्हि प्रकरणाश्रयेण उक्तम् इदं तु उदाहरणं पूर्वकार्ष्ण्यमृत्तिकः इति भवति। एवं रूपेण एतस्य विषये अत्र कैयटेन कथितमस्ति। अग्रे तावत् अपरं वार्तिकं वर्तते। एकादेश प्रसंगस्तु अंतरंगबलीयस्त्वात्। एकादेशस्तु अत्र प्राप्नोति। किं कारणम्? अंतरंगबलीयस्त्वात्। अंतरंगकार्यात् अपेक्षा तस्य बलवत्ता वर्तते। अंतरंगं बलीयो भवति। अंतरंगबलीयस्त्वात् अंतरंगत्वात् बलीयो भवति। तत्र को दोषः? उच्यते वृद्धिविधानम्। तत्र वृद्धिर्विधेया। तत्र वृद्धे विधानं करणीयं भवति। एकादेशस्य उभयाश्रयणात् अन्तादिवद्भावाभावात् वृद्धे अप्रसंगः अर्थात् वृद्धि अत्र न प्राप्नोति। अत्र अपरः कश्चन ब्रूते नैष दोषः आचार्यप्रवृत्तिर्ज्ञापयति। किम् अत्र कृतम्? उच्यते आचार्यप्रवृत्तिर्ज्ञात पूर्वोत्तरपदयोः तावत् कार्यं भवति। अत्र पूर्वोत्तरपदयोः तावत् कार्यं भवति नाम यत् प्राप्तं कार्यं तद् भवति। न एकादेशः। अत्र एकादेशः न भवति पूर्वं। यदयं नेन्द्रस्य परस्य इति प्रतिषेधं शास्ति। नेन्द्रस्य परस्य इति सूत्रं किं करोति तावत् ज्ञातव्यं वर्तते। नेन्द्रस्य परस्य इति सूत्रं तावत् अत्र नेन्द्रस्य परस्य इति सूत्रं कथयति यत् परस्य इन्द्रस्य वृद्धिर्न भवति। अर्थात एवं भूतः शब्दः समस्तः शब्दः अथवा तद्धित प्रत्ययान्त शब्दः यस्मात् उत्तरपदत्वेन इन्द्रस्य परत्वं वर्तते। यथा अत्र सोमेन्द्रः इत्यत्र वर्तते। अत्र इन्द्र शब्दः परे वर्तते। तत्र किं भवति? अत्र आदिवृद्धिर्न भवति। तेन सोमेन्द्रः इत्येव भवति, सौमेन्द्रः इति न भवति इति अत्र समाहितवान्। तो इत्थम् अत्र विचारः जायते यत् अत्र नेन्द्रस्य परस्य प्रतिषेधं शास्त्रे अर्थात् अत्र वृद्धि न भवति। प्रश्नः भवति कथं कृत्वा ज्ञापकम्? उच्यते इन्द्रे द्वौ अचौ। इन्द्र शब्दे द्वौ अचौ वर्तते। इन्द्रः इत्यत्र इ घटकः इकारः, द्रे इति घटकः एकारः। तो तत्र एकः यस्य इति लोपेन ह्रियते। इंद्र घटकः यः द्र घटकः अकारः सः यस्येति लोपेन तस्य अपहारः भवति। अपरः यः वर्तते तस्य एकादेशेन अपहारः भवति। फलतः इंद्र शब्दः अनचकः सम्पन्नः। तत्र को वृद्धे प्रसंग? अत्र वृद्धिरेव न स्यात्। तात्पर्यं किमस्ति? ऐन्द्रं हविः इति यदा प्रयोगः भवति तदा अत्र द्रघटकः यः कारः तस्य यस्येत्यनेन लोपः। इन्द्रघटकः यः ईकारः तत्र यदा गुणः क्रियते उपेन्द्राः इत्यादि स्थलेषु तत्र किं भवति? तत्र अत्र वृद्धे प्रसंग तत्र
एकादेशे तस्य अपहारः भवति तर्हि इन्द्रशब्दः अनच् का सम्पद्यते तर्हि कथम् अत्र वृद्धे प्रसङ्गः भवति पश्यति तु आचार्यः पूर्वोत्तरपदयोः तावत् कार्यं भवति नैकादेशः यावत् तावत् कार्यं भवति नैकादेशः ततो निन्द्रस्य प्रसिद्धि प्रतिषेधं शास्ति अतः तत्र न दोषः जायते। तो एवं रूपेण अत्र पूर्वान्तवद्भावस्य विषये विचारः सञ्जातः। अधुना परादिवद्भावस्य किं प्रयोजनं भवितुमर्हति इति विचारः सञ्जायते। अथादिवत्वे कानि प्रयोजनानि अथादिवत्वे नाम परादिवद्भावविषये कानि प्रयोजनानि सन्ति तदा उच्यते आदिवत्वे प्रयोजनं प्रगृह्य संज्ञायाम् आदिवत्वे प्रयोजनं प्रगृह्य संज्ञायां वर्तते। कथम आदिवत्वे प्रगृह्य संज्ञायां प्रयोजनं वर्तते तथा अग्नि इति वायु इति अग्नि इति शब्दः वायु इति शब्दः प्रथमा द्विवचनान्तः अग्निः अग्नि अग्नयः वायुः वायु वायवः एवं रूपं चलति अनयोः। तो अग्नि इति वायु इति अत्र अग्नि इति शब्दः द्विवचनान्तः वायु इति शब्दः द्विवचनान्तः फलतः ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण अग्नि इत्यत्र अग्निघटकस्य ईकारस्य वायु इत्यत्र वायुघटकस्य ऊकारस्य अत्र ईदूदे द्विवचनं प्रगृह्यतेन प्रगृह्य संज्ञा भवति। द्विवचनाद्विवचनयोः एकादेशः द्विवचनादिवद् भवति इति अत्र यतो हि अग्नि इत्यत्र अग्नि इति इकारः अत्र यः अत्र वर्तते औ इति तो औ इति यद् वर्तते तत्र किं जायते तत्र किं भवति पूर्वरूपं भवति पूर्वसवर्णदीर्घः भवति प्रथममेव पूर्वसवर्ण इति सूत्रेण तत्र अग्निघटकस्य इकारस्य स्थाने औघटकस्य औ इत्यस्य स्थाने अत्र दीर्घः इ इति जायते पूर्वसवर्णदीर्घः एवं वायु इत्यत्रापि उ इति भवति। तेन अद्विवचनयोः द्विवचनम् अत्र भवति औ इति अद्विवचनं भवति यत् अग्नि इति वायु इति उभयोः स्थाने एकादेशः अत्र परादिवद्भावेन द्विवचनान्तत्वम् अग्नि इत्यस्य वायु इत्यस्य भवति। अनन्तरम् ईदुद्विवचनं प्रगृह्य सूत्रेण प्रगृह्य संज्ञा जायते। तर्हि अत्र यदा आदिवद्भावः न स्वीक्रियते तदा अत्र दोषः द्विवचनान्तत्वमेव उभयोः न भवितुमर्हति। तर्हि एतत् सूत्रस्य प्रवृत्तिः कुत्र भवेत् यदि द्विवचनं प्रगृह्यम् इत्यस्य तदा उच्यते यत्र एकादेशः न भवति नपुंसकलिङ्गे यथा त्रिपुणी जतुनि इत्यत्र स्यात्। अत्र नपुंसकाच्च इति सूत्रेण औ स्थाने इ इति भवति नुमि कृते त्रिपुणी जतुनि इति रूपं जायते। अतः अत्र चरितार्थः स्यात् ईदुद्विवचनं प्रगृह्यम् इति सूत्रस्य किन्तु अग्नि इति वायु इत्यत्र तु न भवितुमर्हति परादिवद्भावं विना इति अतः परादिभावस्य एतत् प्रयोजनं भवितुमर्हति। सुप् तिङाप् विधिषु सुविधि तिङ् विधि आप विधिषु एतस्य प्रयोजनं वर्तते। सुविधि विषये यदा वृक्षे तिष्ठति प्लक्षे तिष्ठति सुपसोः एकादेशः भवति अत्र सुपः आदिवद्भावात् भवति अत्र सुप् आदिवद्भाव जायते। यथा शक्यते कर्तुं सुबन्तं पदम् यथा शक्यते कर्तुं सुबन्तं पदम् यथा शक्यते अर्थात एवं रूपेण अत्र सुबसुबोः एकादेशः सुपः आदिवद् भवति तेन तस्य सुबन्तत्वं परादिवद्भावेन सम्पद्यते सुबन्तं पदं भवति। क्व तर्हि स्यात् यत्र एकादेशः न भवति यदा वृक्षस्तिष्ठति प्लक्षस्तिष्ठति अत्र तु एकादेशः नास्ति अत्र तस्य पदत्वं स्यात्।
एवं तिंग विषय पचे यजे पच धातोः यज धातोः तत्र प्रथम पुरुष एक वचने पचे इति यजे इति भवति। तिंग तिंगयोः एकादेशः अत्र तिंग आदिवत् भवति आदिवत् भावेन तत्र तिङन्तत्वम् आदाय पदसंज्ञाकार्यं भवति। यथा शक्यते कर्तुं तिङन्तं पदम् क्व तर्हि स्यात् यत्र एकादेशः न भवति यथा पचति इत्यत्र यजति इत्यत्र अत्र तु भवति तिङन्तं पदम् अन्यत्र न स्यात्। आप इति विषये खट्वा माला इति वर्तते। आप अनापोः एकादेशः वर्तते अत्र सः आपः आदिवत् भवति। यथा शक्यते कर्तुम् आवान्तात् सोर् लोपः भवति अन्तात् सकारस्य लोपः भवति। क्व तर्हि स्यात् यत्र एकादेशः न स्यात् यस्य कृञ्चा उष्णिया देव विषा इत्यत्र वर्तते। एवं आङ्ग्रहणे पद विधौ इत्यप्रयोजनं वर्तते परादिगत भावस्य। आङ्ग्रहणे पद विधौ प्रयोजनं वर्तते। यथा अद्याहते कदा हते तो अद्य आहते कदा आहते इत्यत्र आहते इति आङ् वर्तते। अत्र आङ्गनागोः एकादेशः आदिवत् भवति। अद्याहते कदा हते तेन अत्र किं भवति आत्मनेपदस्य विधानं भवति आङ्गोयमहना तदा आङ्गोयमहना इति आत्मनेपदस्य भवति। अन्यथा अत्र न स्यात् यदा पूर्वान्त परादिवत् भावानाङ्गीक्रियते तर्हि क्व स्यात् सूत्रस्य व्यर्थता स्यात् किन्तु न स्यात्। यत्र एकादेशः न वर्तते तत्र स्यात् यथा आहते इत्यत्र। तो एवं एतस्य सूत्रस्य विचारः अत्र भूयान् वर्तते। अपरः अपि विचारः अवशिष्टः वर्तते किन्तु समयाभावात् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।